हृदम्भोजपीठे भवन्मूर्तिमावाहयामि। लसद्भावसिंहासनं कल्पयामि। सुगन्धादिपुष्पाक्षतैः धूपदीपादिभिः पूजयामि। रसस्वादु नैवेद्यमावेदयामि। महादिव्यनीराजनं दर्शयामि। अनेकोपचारैः सदा पूजयामि। श्रीसुप्रभातादि एकान्तसेवैः सदा पादपद्मार्चनं मानसा कल्पयामि। भवद्दिव्य सद्भावना भव्य वासन्तमाशेन।